ఓం నమో వెంకటేశాయ. మనం 9 విధములైనటువంటి భక్తి మార్గాల గురించి చెప్పుకుంటూ ఉన్నాము. వాటిల్లో శ్రవణం, కీర్తనం అనేటటువంటి 2 భక్తి మార్గాలకు సంబంధించిన విషయాల్ని మనం సంక్షేపంగా చెప్పుకుని ఉన్నాము. ఇక దాంట్లో 3వ మార్గంగా చెప్పినటువంటిది స్మరణం. శ్రవణం కీర్తనం విష్ణోః స్మరణం అంటే మనస్సులో నిరంతరం భగవంతుణ్ణి స్మరిస్తూ ఉండడం, ఆయన నామస్మరణ చేయడం. ఈ భక్తి మార్గం ద్వారా తరించిన వారిలో మనం చెప్పుకోవలసిన ముఖ్యమైనటువంటి వ్యక్తి ప్రహ్లాదుడు. ఇతడు భక్త ప్రహ్లాదుడుగా లోకప్రసిద్ధి చెందాడు. ఇతను పుట్టుకతోటే అత్యంత విష్ణు భక్తుడు. దీనికి కారణం తన తల్లి గర్భంలో ఉండగా నారద మహర్షి చేసినటువంటి ఉపదేశం. ఇదే విషయాన్ని మనకి పురాణాల్లో చెబుతూ గుణైరళమసంఖ్యేయై మాహాత్మ్యం తస్య సూచ్యతే వాసుదేవే భగవతి యస్య నైసర్గికీ స్థితి అంటారు. ప్రహ్లాదుడికి అనేకమైనటువంటి సద్గుణములు ఉన్నప్పటికీ ఆయన గొప్పతనాన్ని సూచించే ఒకే లక్షణం ఏమిటి అంటే వాసుదేవే భగవతి తస్య నైసర్గికీ స్థితి. నైసర్గికీ స్థితి అంటే దానంతటదే స్వభావ సిద్ధంగా ఏర్పడినటువంటి భక్తి. ఇదే ప్రహ్లాదుడి యొక్క గొప్పతనాన్ని సూచిస్తూ ఉన్నది అని చెప్పి మనకి తెలియజేస్తున్నారు. ఇక సాధారణంగా బాల్యంలో పిల్లలందరికీ కూడా క్రీడల యందు ఆసక్తి ఉంటుంది. కానీ ఈ ప్రహ్లాదుడికి న్యస్త క్రీడన గోబాలః అంటే విడిచిపెట్టబడినటువంటి ఆట వస్తువులు కలిగిన వాడు న్యస్త క్రీడనక అంటే ఆటలు మొదలైన వాటి యందు ఏ విధమైనటువంటి ఆసక్తి లేకుండా జడవత్ తన్మనస్తయ. అందరూ చూసి వాళ్ళు ఏమనుకునేవారంటే అయ్యో జడుల్లా ఉన్నాడు, ఇతనికి సాంసారికమైనటువంటి విషయములందు ఆసక్తి లేదే అని అనుకునేవారట. ఇతడు కృష్ణగ్రహ గృహీతాత్మ అంటే ఒక అయస్కాంతం ఇనుమును ఏ విధంగా ఆకర్షిస్తుందో అదేవిధంగా కృష్ణభక్తి అనేటటువంటిది ఈయన యొక్క బుద్ధిని ఆకర్షించింది. అంటే నిరంతరం కృష్ణచింతనంలోనే ఆయన యొక్క జీవితం గడుస్తూ ఉండేది. ఇటువంటి వాడు నవేద జగదీదృశం మనలాగా నామరూపాత్మకంగా కనిపించేది కాదుటి జగత్తు. ఇతనికి సర్వం విష్ణుమయం జగత్ అన్నట్టుగా మొత్తం జగత్తంతా విష్ణు స్వరూపంగానే ఆయన కనిపించేది అని. ఇంకా ఆసీన పర్యటన్ అశ్నన్. ఆసీన అంటే కూర్చుని ఉన్నా, పర్యటన్ ఇటు అటు తిరుగుతూ ఉన్నా, అశ్నన్ ఏదైనా భుజిస్తూ ఉన్నా, శయాన పడుక్కుని ఉన్నా, ప్రపిబన్ ఏదైనా తాగుతూ ఉన్నా, బ్రువన్ ఏదైనా మాట మాట్లాడినా ఇవన్నీ కూడా గోవింద పరిరంభిత గోవింద్రియందు ఐక్యమైనటువంటి మనస్సు కలిగిన వాడికి ఇవేమీ ఈ సాంసారికమైన విషయాలు ఏమీ పట్టవు. నిరంతరం భగవద్ధ్యానమే అతని బుద్ధిలో ఎప్పుడూ ప్రసరిస్తూ ఉంటుంది అని. ఇక విద్యారంభం నిమిత్తమై ప్రహ్లాదుణ్ణి శుక్రాచార్యుని పుత్రులైనటువంటి చండామర్కులు అనేటటువంటి వారి దగ్గరికి పంపిస్తాడు. ఆ పంపించిన తర్వాత మళ్ళీ తిరిగి వచ్చిన తర్వాత ప్రహ్లాదుణ్ణి హిరణ్యకశిపుడు అంటే తన తండ్రి ఈ విధంగా ప్రశ్న వేస్తాడు. నాయనా, నువ్వు గురువుగారి దగ్గర చదువుకున్న విషయాల్లో నీకు తోచిన ఒక ఉత్తమమైన విషయాన్ని చెప్పమంటే ఆ సందర్భంలో చెప్పినదే ఇప్పుడు మనం ప్రస్తుతం వివరించుకుంటున్నటువంటి ఈ శ్లోకం. ఏం చెబుతాడు అంటే శ్రవణం కీర్తనం విష్ణోః స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యమాత్మనివేదనం అని చెప్పి ఈ 9 రకాల భక్తి మార్గాల్ని చెప్పి ఇది పుంసార్పిత విష్ణువు భక్తిశ్చేన్నవలక్షణ క్రియతే భగవత్యద్భ తన్మన్యే అధీతముత్తమం అని. అంటే విష్ణువుయందు ఈ 9 రకములైనటువంటి భక్తి మార్గాలు కలిగి ఉండి ఏ పురుషుడైతే సాక్షాత్తుగా భగవంతునికి ఈ విధమైనటువంటి భక్తి మార్గముల ద్వారా తనని తాను సమర్పించుకుంటాడో అదే
ముఖ్యమైనటువంటి చదువు అని నా అభిప్రాయము, తన్మన్యే, నేను అనుకుంటున్నాను అని చెప్పాడు. అంటే భగవంతుని గూర్చి తెలియజేసే చదువు ఏదైతే ఉందో అదే చదువు తప్ప మిగిలినవన్నీ కూడా మోక్షప్రదములు కావు కనుక అవి కేవలం లౌకికమైనటువంటి సుఖాలను మనకు అందించేవే అవుతాయి అని ఈ విధంగా ప్రహ్లాదుడి యొక్క ఒక మాట చూసినా, ఆయన యొక్క చేష్టని మనం పరిశీలించినా అది అంతా కూడా భగవత్ స్మరణానికి సంబంధించిందే అయి ఉన్నది. కనుక ఇట్టి స్మరణ మార్గంలో ఆయన తరించి ఉన్నాడు. మనం కూడా గోవిందుని నిరంతరం మనస్సులో తరిస్తూ స్మరిస్తూ తరిద్దాము. కనుక ఆ గోవిందనామాన్ని మనసులో స్మరిస్తూ ఈనాటి వేదపారాయణాన్ని ప్రారంభం చేస్తూ ఉన్నాం. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ప్రాణో వై వై ప్రాణః ప్రాణో వై ఇది ప్రాణః ఏష ఏష వై వా ఏషః యదేష ఏష యత్ యదుపాగుంషురుపాగుంషుర్యద్యదుపాగుంషుః పాగుంషుర్యద్యదుపాగుంషురుపాగుంషుర్యత్ పాగుంషురిత్యుపాగుంషుః పాగుంషుపాత్రేణోపాగుంషుపాత్రేణ యద్యదుపాగుంషుపాత్రేణ పాగుంషుపాత్రేణ ప్రథమః ప్రథమ ఉపాగుంషుపాత్రేణోపాగుంషుపాత్రేణ ప్రథమః పాగుంషుపాత్రేణేత్యుపాగుంషుపాత్రేణ ప్రథమశ్చ ప్రథమః ప్రథమశ్చ ఉత్తమ ఉత్తమశ్చ చోత్తమః ఉత్తమశ్చ చోత్తమ ఉత్తమశ్చ తమ ఇత్యుత్తమః గ్రహౌ గ్రహౌ చ గ్రహౌ గ్రహౌ గృహ్యేతే గృహ్యేతే గ్రహౌ గ్రహౌ గృహ్యేతే గృహ్యేతే ప్రాణం ప్రాణం గృహ్యేతే గృహ్యేతే ప్రాణం గృహ్యేతే ఇది గృహ్యేతే ప్రాణమేవైవ ప్రాణం ప్రాణమేవ ప్రాణమితి ప్రాణం ఏవాన్వన్వేవైవానో ప్రయంతి ప్రయంత్యన్వను ప్రయంతి ప్రయంతి ప్రాణం ప్రాణం ప్రయంతి ప్రయంతి ప్రాణం ప్రయంతీతి ప్రాయంతి ప్రాణమన్వను ప్రాణం ప్రాణమనో ప్రాణమితి ప్రాణం అనోదురన్వనోదుయంతి యంత్యుదుద్యంతి ప్రజాపతి ప్రజాపతిర్యంతి యంతి ప్రజాపతి ప్రజాపతిర్వై వై ప్రజాపతిః ప్రజాపతిర్వై ప్రజాపతిరితి ప్రజాపతి ఏష ఏష వై వా ఏషః ఏష యద్యదేష ఏష యత్ ఆగ్రయణో యద్యదాగ్రయణః ఆగ్రయణః ప్రాణః ప్రాణ ఆగ్రయణ ఆగ్రయణః ప్రాణః ఉపాగుంషురుపాగుంషుః ప్రాణః ప్రాణ ఉపాగుంషుః ప్రాణ ఇతి ప్రాణః ఉపాగుంషుః పత్నీః పత్నీరుపాగుంషురుపాగుంషుః పత్నీః ఉపాగుంషురిత్యుపాగుంషుః పత్నీః ప్రజాః ప్రజాః పత్నీః పత్నీః ప్రజాః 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 ప్రజా ఇతి ప్రజాః ప్రజనయంతి జనయంతి ప్రజనయంతి జనయంతి యద్యజ్జనయంతి జనయంతి యత్ ఉపాగుంషుపాత్రేణోపాగుంషుపాత్రేణ యద్యదుపాగుంషుపాత్రేణ ఉపాగుంషుపాత్రేణ పాత్నీవతం పాత్నీవతముపాగుంషుపాత్రేణోపాగుంషుపాత్రేణ పాత్నీవతం ఉపాగుంషుపాత్రేణేత్యుపాగుంషు పాత్రేణ పాత్నీవతమాగ్రయణాదాగ్రయణాత్ పాత్నీవతం పాత్నీవతమాగ్రయణాత్ పాత్నీవతమితి పాత్నీవతం ఆగ్రయణాత్ గృహ్ణాతి గృహ్ణాత్యాగ్రయణాదాగ్రయణాత్ గృహ్ణాతి గృహ్ణాతి ప్రజానాం ప్రజానాం గృహ్ణాతి గృహ్ణాతి ప్రజానాం ప్రజననాయ ప్రజననాయ ప్రజానాం ప్రజానాం ప్రజననాయ ప్రజానామితి ప్రజానాం ప్రజననాయ తస్మాత్ తస్మాత్ ప్రజననాయ ప్రజననాయ తస్మాత్ ప్రజననాయేతి ప్రజననాయ తస్మాత్ ప్రాణం ప్రాణం తస్మాత్ తస్మాత్ ప్రాణం ప్రాణం ప్రజాః ప్రాణం ప్రాణం ప్రజాః ప్రాణమితి ప్రాణం ప్రజా అన్వను ప్రజా అను ప్రజా ఇతి ప్రజాః ప్రాణ్వను ప్రజాయంతే జాయంతే ప్రజాయంతే జాయంతే దేవా దేవా జాయంతే జాయంతే
देवाः देवा वै वै देवा देवा वै वा इत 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 इतो वै वा इत इतः इतः पत्नीः पत्नीरित इत इत इतः पत्नीः इत इत इतीतः इतः पत्नीः सुवर्गं सुवर्गं पत्नीः पत्नीः सुवर्गं सुवर्गं लोकं लोकगो सुवर्गगो सुवर्गं लोकं सुवर्गमिति सुवहागम् लोकमजिगागुं सन्नजिगागुं सन् लोकं लोकमजिगागुं सन् जिगागुं सन्ते ते जिगागुं सन्न जिगागुं सन्ते सुवर्गं सुवर्गं ते सुवर्गं सुवर्गं लोकं लोकगुं सुवर्गगुं सुवर्गं लोकं सुवर्गमिति सुवहागं लोकं नन लोकं लोकं प्राजानन्न जानन् प्रजानन् जानन्ते ते जानन्न जानन्ते एतमेतन्ते त एतम् एतं पात्नीवतं पात्नीवतमेतमेतं पात्नीवतम् पात्नीवतमपश्यन्न पश्यन् पात्नीवतं पात्नीवतमपश्यन् पात्नीवतमिति पात्नीवतम् अपश्यन्तं तमपश्यन्न पश्यन्तम् तमगृह्णता गृह्णत तं तमगृह्णता गृह्णतस्ततो गृह्णता गृह्णत ततः वै वै ततस्ततो वै वै ते वै वै ते सुवर्गगो सुवर्गं ते सुवर्गं सुवर्गं लोकं लोकगो सुवर्गगो सुवर्गं लोकं सुवर्गमिति सुवहागं लोकं प्रलोकं लोकं प्राजानन् न जानन् प्रप्राजानन् अजानन यद्यदजानन्न जानन यत् आत्मीवतः पात्मीवतो यद्यत् पात्मीवतः पात्नीवतो गृह्यते गृह्यते पात्नीवतः पात्नीवतो गृह्यते पात्मीवत इति पात्नीवतः गृह्यते सुवर्गस्य सुवर्गस्य गृह्यते गृह्यते सुवर्गस्य लोकस्य लोकस्य सुवर्गस्य सुवर्गस्य लोकस्य स्वर्गस्येति सुवहागस्य लोकस्य प्रज्ञात्यै प्रज्ञात्यै लोकस्य लोकस्य प्रज्ञात्यै प्रज्ञात्यै सह प्रज्ञात्यै प्रज्ञात्यै सह प्रज्ञात्या इति प्राज्ञात्यै सोमः सोमः स सोमः सोमो नन सोमः सोमो नातिष्ठता तिष्ठत नातिष्ठता स्त्रीभ्यः स्त्रीभ्यो तिष्ठता तिष्ठत स्त्रीभ्यः स्त्रीभ्यो गृह्यमाणो गृह्यमाणस्त्रीभ्यः स्त्रीभ्यो गृह्यमाणः गृह्यमाणस्तन्तं गृह्यमाणो गृह्यमाणस्तं घृतं घृतं तं घृतं घृतं वज्रं वज्रं घृतं घृतं वज्रं वज्रं कृत्वा कृत्वा वज्रं वज्रं कृत्वा घ्नन् कृत्वा घृत्वा घ्नन् घ्नन्तमघ्नन्नघ्नन्तं तन्निरिन्द्रियं निरिन्द्रियं तन्निरिन्द्रियं निरिन्द्रियं भूतं भूतं निरिन्द्रियं निरिन्द्रियं भूतं निरिन्द्रियमिति निः इन्द्रियं भूतमगृह्णन् गृह्णन् भूतं भूतमगृह्णन् गृह्णन् तस्मात् तस्माद् गृह्णन् गृह्णन् तस्मात् तस्मात् स्त्रियस्त्रियस्तस्मात् तस्मात् स्त्रियः स्त्रियो निरिन्द्रिया निरिन्द्रिया स्त्रियस्त्रियो निरिन्द्रियाः निरिन्द्रिया अदायादीरदायादीर्निरिन्द्रिया निरिन्द्रिया अदायादीः निरिन्द्रिया इति निः इन्द्रियाः अदायादीरप्यप्यदायादीरदायादीरपि अपि पापात् पापादप्यपि पापात् पापात् पुगुंसः पुगुंसः पापात् पापात् पुगुंसः उपस्थितरमुपस्थितरं पुगुंसः पुगुंस उपस्थितरम् उपस्थितरं वदन्ति वदन्त्युपस्थितरम् उपस्थितरं वदन्ति उपस्थितरमित्युपस्थितरम् वदन्ति यद्यद् वदन्ति वदन्ति यद् घृतेन घृतेन यद्यद् घृतेन घृतेन पात्नीवतं पात्नीवतं घृतेन घृतेन पात्नीवतं पात्नीवतग् श्रीणाति श्रीणाति पात्नीवतं पात्नीवतग् श्रीणाति पात्नीवतमिति पात्नीवतं श्रीणाति वज्रेण वज्रेण श्रीणाति श्रीणाति वज्रेण वज्रेणैवैव वज्रेण वज्रेणैव एवैनमेनमेवैवैनम् एनं वशे वश एनमेनं वशे वशे कृत्वा कृत्वा वशे वशे कृत्वा गृह्णाति गृह्णाति कृत्वा कृत्वा गृह्णाति गृह्णात्युपयाम गृहीत उपयाम गृहीतो गृह्णाति गृह्णात्युपयाम गृहीतः उपयाम गृहीतोऽस्योपयाम गृहीत उपयाम गृहीतोऽसि उपयाम गृहीत इत्युपयाम गृहीतः असीतीत्यस्यसीतीयाः हेतीत्याः हेयमियमाहाहेयम्
इयं वै वा इयमियं वै वा उपयाम उपयामो वै वा उपयामः उपयामस्तस्मात् तस्मादुपयाम उपयामस्तस्मात् उपयाम इत्युपायामः तस्मादिमामिमान् तस्मात् तस्मादिमाम् प्रजाः प्रजा इमामिमां प्रजाः अन्मनु प्रजाः प्रजा अनु प्रजा इति प्राजाः प्रप्राण्वनुप्राजायन्ते जायन्ते प्रजायन्ते जायन्ते बृहस्पतिसुतस्य बृहस्पतिसुतस्य जायन्ते जायन्ते बृहस्पतिसुतस्य बृहस्पतिसुतस्य ते बृहस्पतिसुतस्य बृहस्पतिसुतस्य ते बृहस्पतिसुतस्येति बृहस्पतिसुतस्य इति तेत इति याः हेतीत्याः ब्रह्म ब्रह्माः ब्रह्मा वै वै ब्रह्म ब्रह्म वै वै देवानां देवानां वै वै देवानां बृहस्पतिर्बृहस्पतिर्देवानां देवानां बृहस्पतिः बृहस्पतिर्ब्रह्मणा ब्रह्मणा बृहस्पतिर्ब्रह्मणा ब्रह्मणैवैव ब्रह्मणा ब्रह्मणैव अस्मा एवैवास्मै अस्मै प्रजा प्रजा अस्मा अस्मै प्रजाः प्रजाः प्रजा इति प्राजाः जनयति जनयति प्रजनयति जनयतीन्दो इन्दो जनयति जनयतीन्दो इन्दो इन्दो इति इन्दो हेतीत्याह हरेतो रेत आह हरेतः रेतो वै वै रेतो वै इन्दुरिन्दुर्वै वा इन्दुः रेतो रेत इन्दुरिन्दुरेतः एवैव रेतो रेत एव तत्तदेवैव तत् दधाति दधाति तत्तद्दधाति इन्द्रियाव इन्द्रियावो दधाति दधातीन्द्रियावः इन्द्रियाव इति इन्द्रियाव इति इन्द्रियावः हेतीत्याः प्रजाः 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 वै वै प्रजाः प्रजा वै प्रजा इति प्राजाः इन्द्रियमिन्द्रियं वै वा इन्द्रियम् इन्द्रियं प्रजाः प्रजा इन्द्रियमिन्द्रियं प्रजाः प्रजा एवैव प्रजाः प्रजा एव प्रजा इति प्राजाः एवास्मा अस्मा एवैवास्मै प्रास्मा अस्मै प्रजनयति जनयति प्रजनयति जनयत्यग्ना अग्ना जनयति जनयत्यग्ना अग्ना इतीत्यग्ना अग्ना इति हेतीत्याह अग्निरग्निराहाग्निः अग्निर्वैवा अग्निरग्निर्वै वैरेतोधा रेतोधा वै वैरेतोधाः पत्नीवः पत्नीवो रेतोधाः पत्नीवः रेतोधा इति रेतः धाः पत्नीव इति पत्नीवः पत्नीव इति पत्नीव इति पत्नीवः हेतीत्याह मिथुनत्वाय मिथुनत्वायाः मिथुनत्वाय मिथुनत्वाय सजोः सजोर्मिथुनत्वाय मिथुनत्वाय सजोः मिथुनत्वायेति मिथुनात्वाय सजोर्देवेन देवेन सजोः सजोर्देवेन सजोरिति साजोः देवेन त्वष्ट्रा त्वष्ट्रा देवेन देवेन त्वष्ट्रा त्वष्ट्रा सोमगो सोमं त्वष्ट्रा त्वष्ट्रा सोमं सोमं पिब पिब सोमगो सोमं पिब पिबेतीति पिब पिबेति हेतीत्याह त्वष्टा त्वष्टाः त्वष्टा वै वै त्वष्टा त्वष्टा वै पशूनां पशूनां वै वै पशूनां मिथुनानां मिथुनानां पशूनां मिथुनानां रूपकृद्रूपकृन् मिथुनानां रूपकृद्रूपम् रूपकृदिति रूपाकृत् रूपमेवैव रूपमेव पशुषु पशुष्वेवैव पशुषु दधाति दधाति पशुषु दधाति देवा देवा दधाति दधाति देवाः वै वै देवा वै त्वष्टारं त्वष्टारं वै वै त्वष्टारं त्वष्टारमजिघागुं सन्नजिघागुं सन्त्वष्टारं जिघागुं सन् स्वसो जिघागुं सन्नजिघागुं सन् सः पत्नीः पत्नीः सपत्नीः
पत्नीः प्रप्रपत्नीः पत्नीः प्रापद्यतापद्यत प्रप्रापद्यता तस्मादपि अभिवध्यं वध्यमप्यभिवध्यं वध्यं प्रपन्नं प्रपन्नं वध्यं वध्यं प्रपन्नं प्रपन्नन्न प्रपन्नं प्रपन्नन्न प्रपन्नमिति प्रापन्नं न प्रति प्रति न प्रति प्रति प्रयच्छन्ति यच्छन्ति प्रयच्छन्ति यच्छन्ति तस्मात् तस्मात् यच्छन्ति यच्छन्ति तस्मात् तस्मात् पात्नीवते पात्नीवते तस्मात् तस्मात् पात्नीवते पात्नीवते त्वष्ट्रे त्वष्ट्रे पात्नीवते पात्नीवते त्वष्ट्रे पात्नीवत इति पात्नीवते त्वष्ट्रेऽप्यपि त्वष्ट्रे त्वष्ट्रेऽपि गृह्यते गृह्यतेऽप्यपि गृह्यते गृह्यतेन न गृह्यते गृह्यते न साधयति साधयति न साधयति साधयत्यसन्नाद सन्नात् साधयति साधयत्यसन्नात् असन्नाद्धिह्यसन्नाद सन्नाद्धि प्रजाः प्रजाहि प्रजाः प्रजाः प्रजायन्ते प्रजायन्ते प्रजाः प्रजाः प्रजायन्ते प्रजा इति प्राजाः प्रजायन्ते न प्रजायन्ते प्रजायन्ते न प्रजायन्त इति प्राजायन्ते नान्वनु न नानु अनुवषट् वषडन्वनुवषट् करोति करोति वषट् वषट् करोति करोति यद्यत् करोति करोति यत् यदनुवषट् कुर्यादनुवषट् कुर्यात् यद्यदनुवषट् कुर्यात् अनुवषट् कुर्यात् रुद्रगो रुद्रमनुवषट् कुर्यादनुवषट् कुर्यात् रुद्रम् अनुवषट् कुर्यादित्यनो वषट् कुर्यात् रुद्रम् प्रजाः प्रजा रुद्रगो रुद्रम् प्रजाः प्रजा अन्ववसृजेत् अन्ववसृजेत् प्रजाः प्रजा अन्ववसृजेत् प्रजा इति प्राजाः अन्ववसृजेत् यद्यदन्ववसृजेत् अन्ववसृजेत् यत् अन्ववसृजेदित्यनो अवसृजेत् यन्न यद्यन्न नानुवषट् कुर्यादनुवषट् कुर्यान्नानुवषट् कुर्यात् अनुवषट् कुर्यादशान्तमशान्तमनुवषट् कुर्यादनुवषट् कुर्यादशान्तम् अनुवषट् कुर्यादित्यनो वषट् कुर्यात् अशान्तमग्नीदग्नीदशान्तमशान्तमग्नीत् अग्नीत् सोमको सोममग्नीदग्नीत् सोमम् अग्नीदित्यग्नीत् सोमम् भक्षयेत् भक्षयेत् सोमको सोमम् भक्षयेत् भक्षयेदुपागुंषु पागुंषु भक्षयेत् भक्षयेदुपागुंषु पागुष्वन्वनु पागुंषु पागुष्वनु पागुष्वित्युपागुंषु अनुवषट् वषडन्वनुवषट् वषट् करोति करोति वषट् वषट् करोति करोति न करोति करोति न रुद्रगो रुद्रन्न न रुद्रम् रुद्रम् प्रजाः प्रजा रुद्रगो रुद्रम् प्रजाः प्रजा अन्ववसृजत्यन्ववसृजति प्रजाः प्रजा अन्ववसृजति प्रजा इति प्राजाः अन्ववसृजति शान्तगो शान्तमन्ववसृजत्यन्ववसृजति शान्तम् अन्ववसृजतीत्यनो अवसृजति शान्तमग्नीरग्नीत् शान्तगो शान्तमग्नीत् अग्नीत् सोमको सोममग्नीदग्नीत् सोमम् अग्नीदित्यग्नीत् सोमम् भक्षयति भक्षयति सोमको सोमम् भक्षयति भक्षयत्यग्नीदग्नीत् भक्षयति भक्षयत्यग्नीत् अग्नीन्नेष्टुर्नेष्टुरग्नीदग्नीन्नेष्टुः अग्नीदित्यग्नीत् नेष्टुरुपस्थमुपस्थन्नेष्टुर्नेष्टुरुपस्थम् उपस्थमोपस्थमुपस्थमा उपस्थमित्युपास्थम् आसीदसीदासीदा सीदनेष्टर्नेष्टः सीदसीदनेष्टः नेष्टः पत्नीम् पत्नीन्नेष्टर्नेष्टः पत्नीम् पत्नीमुदानयोदानय पत्नीम् पत्नीमुदानय उदानयेतीत्युदानयोदानयेति उदानयेत्युतो आनय हेतीत्याह आहाग्नीदग्नीदाहाग्नीद् अग्निदेवैवाग्निदग्निदेवा अग्नीदित्यग्नीद् नेष्टरिनेष्टर्येवैव नेष्टरि नेष्टरिरेतो रेतो नेष्टरिनेष्टरिरेतः रेतो तथाति तथाति रेतो रेतो तथाति तथाति नेष्टा नेष्टा तथाति तथाति नेष्टा नेष्टा पत्न्याम् पत्न्याम्
पत्न्यान्नेष्टानेष्टापत्न्याम् पत्न्यामुद्गात्रोद्गात्रा पत्न्याम् पत्न्यामुद्गात्रा गात्रा सगं समुद्गात्रोद्गात्रा सम् उद्गात्रेत्युतोद्गात्रा ख्यापयति ख्यापयति सगं संख्यापयति ख्यापयति प्रजापतिः प्रजापतिः ख्यापयति ख्यापयति प्रजापतिः प्रजापतिर्वै वै प्रजापतिः प्रजापतिर्वै प्रजापतिरिति प्रजापतिः एष एष वै वा एषः एष यद्यदेष एष यद्गातोद्गाता यद्यदुद्गाता उद्गाता प्रजानाम् प्रजानामुद्गातोद्गाता प्रजानाम् उद्गातेत्युदुद्गाता प्रजानाम् प्रजननाय प्रजननाय प्रजानाम् प्रजानाम् प्रजननाय प्रजानामिति प्रजननायापोपः प्रजननाय प्रजननायापः प्रजननायेति प्रजननाय उपोपापोप उपा प्रप्रोपोप प्रवर्तयति वर्तयति प्रवर्तयति रेतो रेतो वर्तयति वर्तयति रेतः एवैव रेतो रेत एव तत्तदेवैव तत् सिञ्चति सिञ्चति तत्तत्सिञ्चति चूरुणोरुणा सिञ्चति सिञ्चत्यूरुणा ूरुणोपोपोरुणोरुणोपा प्रवर्तयति वर्तयति प्रवर्तयति चूरुणोरुणा वर्तयति वर्तयत्यूरुणा ऊरुणा हि ह्यूरुणोरुणा हि रेतो रेतो हि रेतः रेतस्सिच्यते सिच्यते रेतो रेतस्सिच्यते सिच्यते नग्नं कृत्य सिच्यते सिच्यते नग्नं कृत्य नग्नं कृत्योरुम् नग्नं कृत्येति नग्नं कृत्य ऊरुमुपोपोरुमुरुमुपा प्रवर्तयति वर्तयति प्रवर्तयति वर्तयति यदा यदा वर्तयति वर्तयति यदा यदा हि नग्नो नग्नो हि नग्नः नग्न ऊरुरुरुर्नग्नो नग्न ऊरुरुर्भवति भवत्यूरुरुर्भवति भवत्यथा च भवति भवत्यथा मिथुनी मिथुन्यथाथ मिथुनी भवतो भवतो मिथुनी मिथुनी भवतः भवतोऽथ भवतो भवतोऽथ अथ रेतो रेतोऽथ रेतः रेतः सिच्यते सिच्यते रेतो रेतः सिच्यते सिच्यतेऽथ सिच्यते सिच्यतेऽथ प्रजाः प्रजा अथाथ प्रजाः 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 प्रजा इति प्रजाः जायन्ते जायन्ते प्रजायन्ते जायन्त इति जायन्ते इन्द्रो वृत्रं वृत्रमिन्द्र इन्द्रो वृत्रं वृत्रमहन्नहन् वृत्रं वृत्रमहन् हन्तस्य तस्याहन्नहन्तस्य तस्य शीर्षकपालकं शीर्षकपालं तस्य शीर्षकपालं शीर्षकपालमुदुच्छीर्षकपालको शीर्षकपालमुद शीर्षकपालमिति शीर्षकपालम् उदौ उपजदौ जदुदौ उपजद औपजत्सस औपजदौपजत्सः द्रोणकलशो द्रोणकलशः द्रोणकलशः द्रोणकलशो भवद भवद्रोणकलशो द्रोणकलशो भवत् द्रोणकलश इति द्रोणकलशः तस्मात् तस्माद् भवद भवत्तस्माद् तस्मात् सोमः सोमस्तस्मात् तस्मात् सोमः सोमः सगं सगं सोमः सोमः समस्रवदस्रवत्सगो समस्रवत् अस्रवत्ससो अस्रवदस्रवत्सः हारियोजनो हारियोजनस्तस हारियोजनः हारियोजनो भवद भवद्धारियोजनो हारियोजनो भवद् हारियोजन इति हारियोजनः भवत्तन्तमभवद भवत्तं तं विविदं तं विचिकित्सद चिकित्सद्विव्यचिकित्सद् अचिकित्सज्जुहवानी जुहवानी अचिकित्सज्जुहवानी जुहवानी मामा जुहवानी जुहवानी मा हौषा हौषा मामा हौषा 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 हौषामिति
इति स इति सः सोमन्यता मन्यत स सोमन्यता मन्यत यद्यदमन्यता मन्यत यत् होष्यामि होष्यामि यद्यद्धोष्यामि होष्याम्याम मामगुं होष्यामि होष्याम्यामम् मामगुं होष्यामि होष्याम्याम मामगुं होष्यामि होष्यामि यद्यद्धोष्यामि होष्यामि यत् यन्न यद्यन्न होष्यामि होष्यामि न होष्यामि होष्यामि यज्ञवेशसं यज्ञवेशसगुं होष्यामि होष्यामि यज्ञवेशसं यज्ञवेशसं करिष्यामि करिष्यामि यज्ञवेशसं यज्ञवेशसं करिष्यामि यज्ञवेशसमिति यज्ञवेशसं करिष्यामीति करिष्यामि करिष्यामीति तन्तमिति तितं मध्रियता ध्रियतदं तमध्रियता ध्रियत होतु गुं होतु मध्रियता ध्रियत होतुं होतु गुंसस होतु गुं होतु गुंसः अग्निरग्निः ससोऽग्निः अग्निरब्रवीदब्रवीदग्निरग्निरब्रवीद् अब्रवीन्ननाब्रवीदब्रवीन्न नमयि मयि न नमयि मय्याम मामं मयि मय्यामम् मामगुं होष्यसि होष्यस्याम मामगुं होष्यसि होष्यसीतीति होष्यसि होष्यसीति तन्तमिति तं धानाभिर्धानाभिस्तन्तन्धानाभिः धानाभिः श्रीणाद श्रीणार्थानाभिर्धानाभिः श्रीणाद श्रीणात्तन्तमश्रीणाद श्रीणात्तम् तगुं श्रुतं तन्तगुं श्रुतं श्रुतं भूतं भूतगुं श्रुतगुं श्रुतं भूतं भूतमजुहोद जुहोत् भूतं भूतमजुहोत् जुहोद्यद्यदजुहोदजुहोद्यत् धानाभिर्धानाभिर्यद्यत्थानाभिः धानाभिर्हारियोजनगुं हारियोजनं धानाभिर्हारियोजनम् हारियोजनग् श्रीणाति श्रीणाति हारियोजनगुं हारियोजनग् श्रीणाति हारियोजनमिति हारियोजनम् श्रीणाति श्रुतत्वाय श्रुतत्वाय श्रीणाति श्रीणाति श्रुतत्वाय श्रुतत्वाय श्रुतगुं श्रुतगुं श्रुतत्वाय श्रुतत्वाय श्रुतं श्रुतत्वायेति श्रुतात्वाय श्रुतमेवैव श्रुतगुं श्रुतमेव एवैनमेनमेवैवैनम् एनं भूतं भूतमेनमेनं भूतं भूतं जुहोति जुहोति भूतं भूतं जुहोति जुहोति बह्वीभिर्बह्वीभिर्जुहोति जुहोति बह्वीभिः बह्वीभिः श्रीणाति श्रीणाति बह्वीभिर्बह्वीभिः श्रीणाति श्रीणात्येतावतीरेतावती श्रीणाति श्रीणात्येतावतीः एतावती रेवैवैतावती रेतावती रेवा एवास्यामुष्मिन्नमुष्मिन्नस्यामुष्मिन् लोके लोके मुष्मिन्नमुष्मिन् लोके लोके कामदुघाः कामदुघा लोके लोके कामदुघाः कामदुघा भवन्ति भवन्ति कामदुघाः कामदुघा भवन्ति कामदुघा इति कामदुघाः भवन्त्यथो अथो भवन्ति भवन्त्यथो अथो खलु खल्वथो अथो खलु अथो इत्यथो खल्वाहुराहुः खलु खल्वाहुः आहुरेता एता आहुराहुरेताः एता वै वा एता एता वै वा इन्द्रस्येन्द्रस्य वै वा इन्द्रस्य इन्द्रस्य पृष्णयः पृष्णय इन्द्रस्येन्द्रस्य पृष्णयः पृष्टयः कामदुघाः कामदुघाः पृष्टयः पृष्टयः कामदुघाः कामदुघा यद्यत् कामदुघाः कामदुघा यत् कामदुघा इति कामादुघाः हारियोजनीर्हारियोजनीर्यद्यत् हारियोजनीः हारियोजनीरिति हारियोजनीर्हारियोजनीरिति हारियोजनीरिति हारियोजनीः तस्मात् तस्मादिति तस्मात् तस्मात् बह्वीभिर्बह्वीभिस्तस्मात् तस्मात् बह्वीभिः बह्वीभिः श्रेणीयात् श्रेणीयात् बह्वीभिर्बह्वीभिः श्रेणीयात् श्रेणीयादृक्सामे ऋक्सामे श्रेणीयात् श्रेणीयादृक्सामे सामे वै वा अर्क्सामे अर्क्सामे वै ऋक्सामे इत्यर्क्सामे वा इन्द्रस्येन्द्रस्य वै वा इन्द्रस्य इन्द्रस्य हरि हरि इन्द्रस्येन्द्रस्य हरि हरि सोमपानौ सोमपानौ हरि हरि सोमपानौ हरि इति हरि सोमपानौ तयोस्तयोः सोमपानौ सोमपानौ तयोः सोमपानाविति सोमापानौ तयोः परिधयः परिधयस्तयोस्तयोः परिधयः परिधय आधानमाधानं परिधयः परिधय आधानम् परिधय इति परिधयः आधानं यद्यदाधानमाधानं यत् आधानमित्याधानम्
निराधानम् यद प्रहृत्या प्रहृत्य यद्यद प्रहृत्य परिधीन् परिधीन प्रहृत्या प्रहृत्य परिधीन् प्रहृत्येत्य प्राहृत्या जुहुयात् जुहुयात् परिधीन् परिधीन् जुहुयात् परिधीनिति परिधीन् जुहुयादन्तराधानाभ्यामन्तराधानाभ्याम् जुहुयात् जुहुयादन्तराधानाभ्याम् अन्तराधानाभ्याम् घासम् घासमन्तराधानाभ्यामन्तराधानाभ्याम् घासम् अन्तराधानाभ्यामित्यन्तः घासम् प्रघासम् घासम् प्रायच्छेत् यच्छेत् प्रप्रयच्छेत् प्रहृत्य प्रहृत्य यच्छेत् यच्छेत् प्रहृत्या परिधीन् परिधीन् प्रहृत्य प्रहृत्य परिधीन् प्रहृत्येति प्राहृत्या परिधीन् जुहोति जुहोति परिधीन् परिधीन् जुहोति परिधीनिति परिधीन् जुहोति निराधानाभ्याम् निराधानाभ्याम् जुहोति जुहोति निराधानाभ्याम् निराधानाभ्यामेवैव निराधानाभ्याम् निराधानाभ्यामेव निराधानाभ्यामिति निः आधानाभ्याम् एव घासम् घासमेवैव घासम् घासम् प्रप्रघासम् घासम् प्रयच्छति यच्छति प्रप्रयच्छति यच्छत्युन्नेतोन्नेता यच्छति यच्छत्युन्नेता नेता जुहोति जुहोत्युन्नेतोन्नेता जुहोति नेतेत्युतो नेता जुहोति यातयामा यातयामा जुहोति जुहोति यातयामा यातयामेवेव यातयामा यातयामेव यातयामेति यातायामा हि वेवहि केतर्ह्येतर्हि केतर्हि एतर्ह्यध्वर्युरध्वर्युरेतर्ह्येतर्ह्यध्वर्युः ध्वर्युस्वगाकृतस्वगाकृतोध्वर्युरध्वर्युस्वगाकृतः स्वगाकृतो यद्यत् स्वगाकृतः स्वगाकृतो यत् स्वगाकृत इति स्वगाकृतः ध्वर्युरध्वर्युर्यद्यदध्वर्युः जुहुयात् यथा यथा जुहुयात् जुहुयात् यथा विमुक्तं विमुक्तं यथा यथा विमुक्तं विमुक्तं पुनः पुनर्विमुक्तं विमुक्तं पुनः विमुक्तमिति विमुक्तं पुनर्युनक्ति युनक्ति पुनः पुनर्युनक्ति युनक्ति तादृक् तादृक् युनक्ति युनक्ति तादृक् तादृगेवैव तादृक् तादृगेव एव तत्तदेवैव तत् शीर्षन् शीर्षन् तत्तच्छीर्षन् शीर्षन्नधिनिधायाधिनिधाय शीर्षन् शीर्षन्नधिनिधाय निधाय जुहोति जुहोत्यधिनिधायाधिनिधाय जुहोति अधिनिधायेत्यधिनिधाय शीर्षतः शीर्षतो जुहोति जुहोति शीर्षतः शीर्षतो हि शीर्षतः शीर्षतो हि स हि सः स समभवत् समभवत् स समभवत् समभवत् विक्रम्य विक्रम्य समभवत् समभवत् विक्रम्य समभवदिति सम् अभवत् विक्रम्य जुहोति जुहोति विक्रम्य विक्रम्य जुहोति विक्रम्येति विक्रम्य जुहोति विक्रम्य विक्रम्य जुहोति जुहोति विक्रम्य विक्रम्य हि विक्रम्य विक्रम्य हि विक्रम्येति विक्रम्य इन्द्र इन्द्रो हि इन्द्रः इन्द्रो वृत्रं वृत्रमिन्द्र इन्द्रो वृत्रं वृत्रमहन्नहन् वृत्रं वृत्रमहन् अहन् समृद्ध्यै समृद्ध्या अहन् अहन् समृद्ध्यै समृद्ध्यै पशवः पशवः समृद्ध्यै समृद्ध्यै पशवः समृद्ध्या इति समृद्ध्यै पशवो वै वै पशवः पशवो वै वै वैहार्योजनीः हार्योजनीर्यद्यद्धार्योजनीर्हार्योजनीर्यत् हार्योजनीरिति हार्योजनीः संभिन्द्यात् संभिन्द्यात् यद्यत् संभिन्द्यात् संभिन्द्यादल्पा अल्पाः संभिन्द्यात् संभिन्द्यादल्पाः संभिन्द्यादिति संभिन्द्यात् अल्पा एनमेनमल्पा अल्पा एनम् एनं पशवः पशव एनमेनं पशवः भुञ्जन्तो भुञ्जन्तः पशवः पशवो भुञ्जन्तः भुञ्जन्त उपोपभुञ्जन्तो भुञ्जन्त उपा तिष्ठेरन् तिष्ठेरन्नुपोपतिष्ठेरन् तिष्ठेरनु यद्यत्तिष्ठेरन् तिष्ठेरनु यत् यन्न यद्यन्न संभिन्द्यात् संभिन्द्यान्न संभिन्द्यात् संभिन्द्यात् बहवो बहवः संभिन्द्यात् संभिन्द्यात् बहवः संभिन्द्यादिति संभिन्द्यात् बहव एनमेनं बहवो बहव एनम् एनं पशवः पशव
एनमेनं पशवः पशवो भुञ्जन्तो भुञ्जन्तः पशवः पशवो भुञ्जन्तः भुञ्जन्त उपोपा भुञ्जन्तो भुञ्जन्त उपा उपतिष्ठेरन् तिष्ठेरन्नुपोपतिष्ठेरन् तिष्ठेरन् मनसा मनसा तिष्ठेरन् तिष्ठेरन् मनसा मनसा सगुंसं मनसा मनसासं सम्बाधते बाधते सगोसं बाधते बाधत उभयमुभयं बाधते बाधत उभयम् उभयं करोति करोत्युभयमुभयं करोति करोति बहवो बहवः करोति करोति बहवः बहव एवैव बहवो बहव एव एवैनमेनमेवैवैनम् एनं पशवः पशव एनमेनं पशवः पशवो भुञ्जन्तो भुञ्जन्तः पशवः पशवो भुञ्जन्तः भुञ्जन्त उपोपभुञ्जन्तो भुञ्जन्त उपा उपतिष्ठन्ते तिष्ठन्त उपोपतिष्ठन्ते तिष्ठन्त उन्नेतर्युन्नेतरि तिष्ठन्ते तिष्ठन्त उन्नेतरि उन्नेतर्युपहवमुपहवमुन्नेतर्युन्नेतर्युपहवम् उन्नेतरीत्युतो नेतरि उपहवमिच्छन्त इच्छन्त उपहवमुपहवमिच्छन्ते उपहवमित्युपाहवम् इच्छन्ते यो य इच्छन्त इच्छन्ते यः य एवैव यो य एव एव तत्र तत्रैवैव तत्र सोमपीठः सोमपीठस्तत्र तत्र सोमपीठः सोमपीठस्तन्तगो सोमपीठः सोमपीठस्तम् सोमपीठ इति सोमपीठः तमेवैव तन्तमेव एवा वा वै वै वा वा रुन्धते रुन्धते वावरुन्धते उत्तरवेद्यामुत्तरवेद्यागो रुन्धते रुन्धत उत्तरवेद्या उत्तरवेद्यान्निन्युत्तरवेद्यामुत्तरवेद्यान्नि उत्तरवेद्यामित्युत्तरवेद्या निवपति वपति निवपति भवति पशवः पशवो भवति भवति पशवः पशवो वै वै पशवः पशवो वै उत्तरवेदिरुत्तरवेदिर्वै वा उत्तरवेदिः उत्तरवेदिः पशवः पशव उत्तरवेदिरुत्तरवेदिः पशवः उत्तरवेदिरित्युत्तरवेदिः पशवो हारियोजनीर्हारियोजनीः पशवः पशवो हारियोजनीः हारियोजनीः पशुषु पशुषु हारियोजनीर्हारियोजनीः पशुषु हारियोजनीरिति हारियोजनीः पशुष्वेवैव पशुषु पशुष्वेव एव पशून् पशूनेवैव पशून् पशून् प्रति प्रति पशून् पशून् प्रति प्रतिष्ठापयन्ति स्थापयन्ति प्रतिष्ठापयन्ति स्थापयन्ति स्थापयन्ति ग्रहानुवै वै ग्रहान् ग्रहानुवै वा अन्वनु वै वा अनु प्रजाः प्रजा अन्वनु प्रजाः प्रजाः पशवः पशवः प्रजाः प्रजाः पशवः प्रजा इति प्राजाः पशवः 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 प्रजायन्ते जायन्ते प्रजायन्ते जायन्त उपागुष्वन्तर्यामामुपागुष्वन्तर्यामौ जायन्ते जायन्त उपागुष्वन्तर्यामौ उपागुष्वन्तर्यामावजावयो जावय उपागुष्वन्तर्यामावुपागुष्वन्तर्यामाव उपागुष्वन्तर्यामावित्युपागुंसु अन्तर्यामौ जावयः शुक्रामन्थिनौ शुक्रामन्थिनावजावयो जावयः शुक्रामन्थिनौ अयावय इत्यजा अवयः शुक्रामन्थिनौ पुरुषाः पुरुषाः शुक्रामन्थिनौ शुक्रामन्थिनाविति शुक्रामन्थिनौ पुरुषा ऋतुग्रहान् ऋतुग्रहान् पुरुषाः पुरुषा ऋतुग्रहान् ऋतुग्रहानेकशफा एकशफा ऋतुग्रहान् ऋतुग्रहान् एकशफाः ऋतुग्रहानित्युऋतुग्रहान् एकशफा आदित्यग्रहमादित्यग्रहमेकशफा एकशफा आदित्यग्रहम् एकशफा इत्येकाशफाः आदित्यग्रहं गावो गाव आदित्यग्रहमादित्यग्रहं गावः आदित्यग्रहमित्यादित्यग्रहम् गाव आदित्यग्रह आदित्यग्रहो गावो गाव आदित्यग्रहः आदित्यग्रहो भूयिष्ठाभिर्भूयिष्ठाभिरादित्यग्रह आदित्यग्रहो भूयिष्ठाभिः आदित्यग्रह इत्यादित्यग्रहः भूयिष्ठाभिर्भूयिष्ठाभिर्भूयिष्ठाभिर्भिः ऋग्भिर्गृह्यते गृह्यत ऋग्भिर्गृह्यते ऋग्भिरित्यऋग्भिः तस्मात् तस्मात् गृह्यते गृह्यते तस्मात् तस्मात् गावो गावस्तस्मात् तस्मात् गावः गावः पशूनां पशूनां गावो गावः पशूनां पशूनां भूयिष्ठा भूयिष्ठाः पशूनां पशूनां भूयिष्ठाः भूयिष्ठा यद्यद् भूयिष्ठा भूयिष्ठा यत् यत्रिस्त्रिर्यद्यत्रिः त्रिरुपागुंशुमुपागुंशुं त्रिस्त्रिरुपागुंशुम् उपागुंशुगुं हस्तेन हस्तेनोपागुंशुम्
उपागुंशुगुं हस्तेन उपागुंशुमित्युपा अगुंशुम् हस्तेन विगृह्णाति विगृह्णाति हस्तेन हस्तेन विगृह्णाति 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 तस्मात् विगृह्णाति विगृह्णाति तस्मात् द्वौ द्वौ तस्मात् तस्मात् द्वौ त्रिगुस्त्रीन् द्वौ द्वौ त्रीन् त्रीगुस्त्रीनजा जनयति जनयत्यजा जनयति जनयत्यथाथ जनयति जनयत्यथा वयो वयोथा वयः अवयो भूयसीर्भूयसीरवयो वयो भूयसी भूयसीः पिता पिता भूयसीर्भूयसीः पिता पिता वै पिता पिता वै एष एष वै वा एषः एष यद्यदेष एष यत् आग्रयण आग्रयणो यद्यदाग्रयणः आग्रयणः पुत्रः पुत्र आग्रयणः पुत्रः कलशः कलशः पुत्रः पुत्रः कलशः कलशो यद्यत् कलशः कलशो यत् आग्रयण आग्रयणो यद्यदाग्रयणः आग्रयण उपदस्येदुपदस्येदाग्रयण आग्रयण उपदस्येत् उपदस्येत् कलशात् कलशादुपदस्येदुपदस्येत् कलशात् उपदस्येदित्युपादस्येत् कलशात् गृह्णीयात् गृह्णीयात् कलशात् कलशात् गृह्णीयात् गृह्णीयात् यथा यथा गृह्णीयात् गृह्णीयात् यथा पिता पिता यथा यथा पिता पिता पुत्रं पुत्रं पिता पिता पुत्रं पुत्रं क्षितः क्षितः पुत्रं पुत्रं क्षितः क्षित उपधावत्युपधावति क्षितः क्षित उपधावति उपधावति तादृक् तादृगुपधावत्युपधावति तादृक् उपधावतीत्युपाधावति तादृगेवैव तादृक् तादृगेव एव तत्तदेवैव तत् यद्यत्तद्यत् कलशः कलशो यद्यत् कलशः उपदस्येदुपदस्येत् कलशः कलश उपदस्येत् उपदस्येदाग्रयणादुपदस्येदुपदस्येदाग्रयणात् उपदस्येदित्युपादस्येत् आग्रयणात् गृह्णीयात् गृह्णीयादाग्रयणादाग्रयणात् गृह्णीयात् गृह्णीयात् यथा यथा गृह्णीयात् गृह्णीयात् यथा पुत्रः पुत्रो यथा यथा पुत्रः पितरं पितरं पुत्रः पुत्रः पितरं पितरं क्षितः क्षितः पितरं पितरं क्षितः उपधावत्युपधावति क्षितः क्षित उपधावति उपधावति तादृक् तादृगुपधावत्युपधावति तादृक् उपधावतीत्युपाधावति तादृगेवैव तादृक् तादृगेव एव तत्तदेवैव तत् आत्मात्मा तत्तदात्मा आत्मा वै वा आत्मात्मा वै वा एष एष वै वा एषः एष यज्ञस्य यज्ञस्यैष एष यज्ञस्य यज्ञस्य यद्यद् यज्ञस्य यज्ञस्य यत् आग्रयण आग्रयणो यद्यदाग्रयणः आग्रयणो यद्यदाग्रयण आग्रयणो यत् ग्रहो ग्रहो यद्यद्ग्रहः ग्रहो वा ग्रहो ग्रहो वा कलशः कलशो वा कलशः कलशो वा कलशः कलशो वा पदस्येदुपदस्येत् वावोपदस्येत् उपदस्येदाग्रयणादाग्रयणादुपदस्येदुपदस्येदाग्रयणात् उपदस्येदित्युपादस्येत् आग्रयणात् गृह्णीयात् गृह्णीयादाग्रयणादाग्रयणात् गृह्णीयात् गृह्णीयादात्मन आत्मनो गृह्णीयात् गृह्णीयादात्मनः आत्मन एवैवात्मन आत्मन एव एवाध्यध्येवैवाधि अधियज्ञं यज्ञमध्यधियज्ञम् यज्ञन्निर्निर्यज्ञं यज्ञन्निः निष्करोति करोति निर्निष्करोति विज्ञातो विज्ञातः करोति करोत्यविज्ञातः अविज्ञातो वै वा अविज्ञातो विज्ञातो वै अविज्ञात इत्यविज्ञातः वा एष एष वै वा एषः एष गृह्यते गृह्यत एष एष गृह्यते गृह्यते यद्यद् गृह्यते गृह्यते यत् आग्रयण आग्रयणो यद्यदाग्रयणः आग्रयणस्थाल्या स्थाल्याग्रयण आग्रयणस्थाल्या स्थाल्या गृह्णाति गृह्णाति स्थाल्या स्थाल्या गृह्णाति गृह्णाति वायव्येन वायव्येन गृह्णाति गृह्णाति वायव्येन वायव्येन जुहोति जुहोति वायव्येन वायव्येन जुहोति जुहोति तस्मात् तस्मात् जुहोति जुहोति तस्मात्
गर्भेण गर्भेण तस्मात् तस्मात् गर्भेण गर्भेण विज्ञातेन विज्ञातेन गर्भेण गर्भेण विज्ञातेन विज्ञातेन ब्रह्मः ब्रह्मः विज्ञातेन विज्ञातेन ब्रह्मः विज्ञातेनेत्यविज्ञातेन ब्रह्मः वभृथम वभृथं ब्रह्मः ब्रह्मः वभृथं ब्रह्मेति ब्रह्मा वभृथम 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 वभृथमित्यवभृथम् अवयन्ति यन्त्यवावयन्ति यन्ति परा परा यन्ति यन्ति परा स्थाली स्थालीः परा परा स्थालीः स्थालीरस्यन्त्यस्यन्ति स्थाली स्थालीरस्यन्ति अस्यन्त्युदस्यन्त्यस्यन्त्युदु वायव्यानि वायव्यान्युदुद्वायव्यानि वायव्यानि हरन्ति हरन्ति वायव्यानि वायव्यानि हरन्ति तस्मात् तस्मात् हरन्ति हरन्ति तस्मात् तस्मात् स्त्रियग्स्त्रियं तस्मात् तस्मात् स्त्रियं स्त्रियं जातां जातागस्त्रियग्स्त्रियं जातां परा परा जातां परा यस्यन्ति परा परा स्यन्ति यस्यन्युदु उत्पुमागुं सम्पुमागुं समुदुत्पुमागुं सम्पुमागुं सगुं हरन्ति हरन्ति पुमागुं सम्पुमागुं सगुं हरन्ति हरन्ति यद्यत् हरन्ति हरन्ति यत् पुरोरुचं पुरोरुचं यद्यत् पुरोरुचं पुरोरुचमाः पुरोरुचं पुरोरुचमाः पुरोरुचमिति पुरः रुचं यथा वस्यसे यथा यथा वस्यसे पुरोरुचमाः पुरोरुचं पुरोरुचमाः पुरोरुचमिति पुरः रुचं यथा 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 वस्यसे वस्यसे यथा यथा वस्यसे वस्यस आहरत्याहरति वस्यसे वस्यस आहरति आहरति तादृक् तादृगाहरत्याहरति तादृग् आहरतीत्याहरति तादृगेवैव तादृक् तादृगेव तत्तदेवैव तत् तद्यद्यत्तद्यत् सङ्ग्रहं यद्यद्ग्रहं ग्रहं गृह्णाति गृह्णाति ग्रहं ग्रहं गृह्णाति गृह्णाति यथा यथा गृह्णाति गृह्णाति यथा यथा वस्यसे वस्यसे यथा यथा वस्यसे वस्यस आहृत्याहृत्य वस्यसे वस्यस आहृत्य आहृत्य प्रप्राहृत्याहृत्य प्राहृत्येत्याहृत्य प्रप्राह तादृक् तादृगाः तादृग् तादृगेवैव तादृक् तादृगेव तत्तदेवैव तत् तद्यद्यत्तद्यत् साधयति साधयति यद्यत् साधयति साधयति यथा यथा साधयति साधयति यथा यथा वस्यसे वस्यसे यथा यथा वस्यसे वस्यस उपनिधायोपनिधाय वस्यसे वस्यस उपनिधाय उपनिधाय पक्रामत्य पक्रामत्युपनिधायोपनिधाय पक्रामति उपनिधायेत्युपनिधाय पक्रामति तादृक् तादृग पक्रामत्य पक्रामति तादृक् पक्रामतीत्यपक्रामति तादृगेवैव तादृक् तादृगेव एव तत्तदेवैव तत् यद्यत्तद्यत् यद्वै वै यद्यद्वै यज्ञस्य यज्ञस्य वै वै यज्ञस्य यज्ञस्य साम्ना साम्ना यज्ञस्य यज्ञस्य साम्ना साम्ना यजुषा यजुषा साम्ना साम्ना यजुषा यजुषा क्रियते क्रियते यजुषा यजुषा क्रियते क्रियते शिथिलगुं शिथिलं क्रियते क्रियते शिथिलं शिथिलं तच्छिथिलं शिथिलं तत् यद्यत्तद्यत् यजुर्चा यद्यदृचा दृढं दृढं तत्तद्दृढं दृढं पुरस्तादुपयामाः पुरस्तादुपयामा दृढं दृढं पुरस्तादुपयामाः पुरस्तादुपयामा यजुषा यजुषा पुरस्तादुपयामाः पुरस्तादुपयामा यजुषा पुरस्तादुपयामा इति पुरस्ताद् उपयामाः यजुषा गृह्यन्ते गृह्यन्ते यजुषा यजुषा गृह्यन्ते गृह्यन्त उपरिष्टादुपयामा उपरिष्टादुपयामा गृह्यन्ते गृह्यन्त उपरिष्टादुपयामा उपरिष्टादुपयामा रचोपरिष्टादुपयामा उपरिष्टादुपयामा रचा उपरिष्टादुपयामा इत्युपरिष्टाद् उपयामाः यज्ञस्य यज्ञस्य चर्चा यज्ञस्य यज्ञस्य धृत्यै धृत्यै यज्ञस्य यज्ञस्य धृत्यै धृत्या इति धृत्यै प्राण्यान्यन्यानि प्रप्राण्यानि अन्यानि पात्राणि पात्राण्यन्यान्यन्यानि पात्राणि पात्राणि
పాత్రాణి యుజ్యంతే యుజ్యంతే పాత్రాణి పాత్రాణి యుజ్యంతే యుజ్యంతే నన యుజ్యంతే యుజ్యంతే నాన్యాన్యన్యాని నాన్యాని అన్యాని యాని యాని యన్యాని యన్యాని యాని యాని పరాచీనాని పరాచీనాని యాని యాని పరాచీనాని పరాచీనాని ప్రయుజ్యంతే ప్రయుజ్యంతే పరాచీనాని పరాచీనాని ప్రయుజ్యంతే ప్రయుజ్యంతే ముమముం ప్రయుజ్యంతే ప్రయుజ్యంతే ముం ప్రయుజ్యంత ఇది ప్రాయుజ్యంతే అముమేవైవ ముమముమేవ దేవతైస్తైరేవైవ తైః తైర్లోకం లోకం తైస్తైర్లోకం లోకమభ్యభిలోకం లోకమభి జయతి జయత్యభ్యభిజయతి జయతి పరాం పరాం జయతి జయతి పరాం పరాంగివేవ పరాంగివ వహి వసౌ హ్యసౌ అసౌ లోకో లోకో అసౌ యాని పరాచీనాని పరాచీనాని యాని యాని పరాచీనాని పరాచీనాని ప్రయుజ్యంతే ప్రయుజ్యంతే పరాచీనాని పరాచీనాని ప్రయుజ్యంతే ప్రయుజ్యంతే తాని తాని ప్రయుజ్యంతే ప్రయుజ్యంతే తాని ప్రయుజ్యంత ఇది ప్రాయుజ్యంతే తాన్యన్వను తాని తాన్యను ఓషధయ ఓషధయోన్వన్వోషధయః ఓషధయః పరా పరౌషధయ ఓషధయః పరా భవంతి భవంతి పరా పరా భవంతి భవంతి యాని యాని భవంతి భవంతి యాని యాని పునః పునర్యాని యాని పునః పునః ప్రయుజ్యంతే ప్రయుజ్యంతే పునః పునః ప్రయుజ్యంతే ప్రయుజ్యంతే తాని తాని ప్రయుజ్యంతే ప్రయుజ్యంతే తాని ప్రయుజ్యంత ఇది ప్రాయుజ్యంతే తాన్యన్మను తాని తాన్యను అన్వోషధయ ఓషధయోన్వన్వోషధయః ఓషధయః పునః పునరోషధయ ఓషధయః పునః పునరా పునః పునరా భవంతి భవంత్యా భవంతి భవంతి ప్రభవంతి భవంతి ప్రాణ్యాన్యన్యాని ప్రప్రాణ్యాని అన్యాని పాత్రాణి పాత్రాణి అన్యాన్యన్యాని పాత్రాణి పాత్రాణి యుజ్యంతే యుజ్యంతే పాత్రాణి పాత్రాణి యుజ్యంతే యుజ్యంతే నన యుజ్యంతే యుజ్యంతే నా నాన్యాన్యన్యాని నాన్యాని అన్యాని యాని యాన్యన్యాన్యన్యాని యాని యాని పరాచీనాని పరాచీనాని యాని యాని పరాచీనాని పరాచీనాని ప్రయుజ్యంతే ప్రయుజ్యంతే పరాచీనాని పరాచీనాని ప్రయుజ్యంతే ప్రయుజ్యంతే తాని తాని ప్రయుజ్యంతే ప్రయుజ్యంతే తాని ప్రయుజ్యంత ఇది ప్రాయుజ్యంతే తాన్యన్మను తాని తాన్యను అన్వారణ్యా ఆరణ్యా అన్వన్వారణ్యాః పశవః పశవ ఆరణ్యా ఆరణ్యాః పశవః పశవోరణ్యమరణ్యం పశవః పశవోరణ్యం అరణ్యమపాపారణ్యమరణ్యమపా అపయంతి యంత్యపాపయంతి యాని యాని యంతి యంతి యాని యాని పునః పునర్యాని యాని పునః ప్రయుజ్యంతే ప్రయుజ్యంతే పునః పునః ప్రయుజ్యంతే ప్రయుజ్యంతే తాని తాని ప్రయుజ్యంతే ప్రయుజ్యంతే తాని ప్రయుజ్యంత ఇది ప్రాయుజ్యంతే తాన్యన్వను తాని తాన్యను గ్రామ్య గ్రామ్య అన్వనుగ్రామ్యాః గ్రామ్యాః పశవః పశవో గ్రామ్యా గ్రామ్యాః పశవః గ్రామం గ్రామం పశవః పశవో గ్రామం గ్రామముపావయంత్యుపావయంతి గ్రామం గ్రామముపావయంతి ఉపావయంతి యోయ ఉపావయంత్యుపావయంతి యః ఉపావయంత్యుపావయంతి యో వై వై యో వై గ్రహాణాం గ్రహాణాం వై వై గ్రహాణాం గ్రహాణాన్ నిదానం నిదానం గ్రహాణాం గ్రహాణాన్ నిదానం నిదానం వేద వేద నిదానం నిదానం వేద నిదానమితి నిదానం వేద నిదానవాన్ నిదానవాన్ వేద వేద నిదానవాన్ నిదానవాన్ భవతి భవతి నిదానవాన్ నిదానవాన్ భవతి నిదానవానిది నిదానవాన్ భవత్యాజ్యమాజ్యం భవతి భవత్యాజ్యం ఆజ్యమితి త్యాజ్యమాజ్యమితి యుక్తముక్తమితి యుక్తం ఉక్తం తత్తదుక్తముక్తం తత్ వై వై తత్తద్వై గ్రహాణాం గ్రహాణాం వై వై గ్రహాణాం గ్రహాణాన్ నిదానం నిదానం గ్రహాణాం గ్రహాణాన్ నిదానం నిదానం యన్నిదానం నిదానం యత్ నిదానమితి నిదానం యదుపాగుంషు పాగుంషు యద్యదుపాగుంషు ఉపాగుంషు శగుంసతి శగుంసత్యుపాగుంషు పాగుంషు శగుంసతి ఉపాగుష్విత్యుపాగుంషు శగుంసతి తచ్చగుంసతి శగుంసతి తత్ తదుపాగుష్మంతర్యామయోరుపాగుష్మంతర్యామయోరుపాగుష్మంతర్యామయోః ఆభిర్గీర్భిర్యదతో నమో నమాప్యాయ హరివో వర్ధమానః
यदा स्तोतृभ्यो महि गोत्राजासि भूयिष्ठभाजो अधते स्याम ब्रह्म प्रावादिष्मतन्नो माहासीत् ॐ शान्तिः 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 हरिः ॐ श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।